श्रीमन्नारायणीयम् अथ द्वितीयस्कन्धः षष्ठं दशकं विराट् पुरुषः। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देव रसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलं द्वितलातले द्वे चोणीतलं जगनमम्बर मङ्गनाभिर्वक्षश्च शक्रनिलयस्तव चक्रपाणि ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलन् तव नासिके द्वे लोभत्रपे च भगवन् अधरोत्तरोष्टौ तारागणाश्च दशनाश्च शमनश्च दंष्ट्रा मायाविलासहसितं स्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगन् तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुज मम्बुजाक्ष कुक्षिः समुद्रनिवः वसनन्तु सन्ध्ये शेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्दवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ पदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणो स्तिकुलानि शैलाः नाड्यः सरित्समुदयः सर्वश्च रोम जीयादिदं वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् श्री हरिये नमः। सर्वत्र गोविन्दनाम संकीर्तनं